इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। अजय अभियानान्तर्गतं विमानद्वयेन अद्य प्रातः इस्राएल देशतः 1,70,400 भारतीय नागरिकाः प्रत्यावर्तिताः। इस्राएल सेनया द्वयोः सीमवर्ती ग्रामयोः आक्रमणस्य नेतृत्वकर्तुः एकस्य हमास सेनाध्यक्षस्य वधस्य उल्लेखः कृतः। विदेशमन्त्री एस जयशंकरः वियतनाम सिंगापुरयोः 6 दिवसीय यात्रायां हनोई नगरं सम्प्राप्तवान्। ऋतुविज्ञान विभागेन तमिलनाडु, केरल, जम्मू कश्मीर, लद्दाख, हिमाचल प्रदेशेषु अतिवृष्टेः संभावना प्रख्यापिता। महाराष्ट्रस्य छत्रपति संभाजीनगर जनपदे बसयान दुर्घटनायाम् अद्य प्रातः 12 जनाः दिवंगताः जाताः। राष्ट्रपतिः द्रौपदी मुर्मुः, प्रधानमन्त्री च नरेन्द्र मोदी दुःखं प्रकटितवन्तौ। अपि च ICC इति पुरुषाणां विश्व चषक क्रिकेट प्रतिस्पर्धायाम् अद्य इंग्लैंड अफगानिस्तान दलयोर्मध्ये प्रतिस्पर्धा प्रचलति। अथ वार्ताः विस्तरेण। अजय अभियानान्तर्गतं विमानद्वयम् अद्य प्रातः इस्राएल देशात् 1,70,400 भारतीय नागरिकान् नवदिल्लीम् आनीतवत्। इस्राएल देशतः अजय अभियानान्तर्गतं 74,200 भारतीय नागरिकान् अवलम्ब्य अद्य प्रातः चतुर्थं विमानं नवदिल्ल्याः इंदिरा गांधी अन्ताराष्ट्रिय विमानपत्तनस्थानकं सम्प्राप्तवत्। केन्द्रीय मन्त्रिणो VK सिंहः, कौशल किशोरश्च भारतीय नागरिकेभ्यः त्रिवर्णध्वजं प्रदत्तवन्तौ। विदेश मन्त्रालयेन संघर्षं निध्याय 24 होरापर्यन्तं प्रचल्यमाणः नियन्त्रणकक्षः संस्थापितः। कक्षोऽयं स्थितौ ध्यानं प्रददन् साहाय्यम् उपलब्धयति। भारतीय नागरिकेभ्यः 1-800-11-1-897 इति निःशुल्क दूरभाष संख्या अपि उपलब्धता अस्ति। देशः गतसप्ताहे फिलिस्तीन वासिनः नागरिकान् उत्तरीय गजापट्टी क्षेत्रं त्वरितं रिक्तं कर्तुं सञ्चेतनां प्रसारितवान्। वार्तानुसारेण 10 लाख जनाः दक्षिणीय गजापट्टी क्षेत्रं प्रति पलायनं कृतवन्तः। इस्राएल देशस्य सुरक्षाबलैः हमास दलस्य इतोपि भटः बिलाल अल केन्द्रा मारितः। एतदनन्तरं फिलिस्तीनस्य स्वास्थ्य मन्त्रालयेन संसूचितं यत् इदानीं यावत् गजापट्टी क्षेत्रे 29,23% फिलिस्तीनीयाः नागरिकाः मृताः, अनेके च आहताः। महाराष्ट्रस्य छत्रपति संभाजीनगरे सञ्जाते अद्य लघुबसयानस्य ट्रकयानस्य मध्ये संघट्टे 12 जनाः मृताः, 15 जनाः च आहताः। दुर्घटनेयं गतरात्रौ बैजापुरस्य समृद्धि राजमार्गे सञ्जाता। राष्ट्रपति द्रौपदी मुर्मुः, प्रधानमन्त्री नरेन्द्र मोदी च दुर्घटनायां दुःखं प्रकटितवन्तौ। विदेशमन्त्री सुब्रह्मण्यम जयशंकरः वियतनाम सिंगापुरयोः 6 दिवसीय यात्रायाम् अद्य हनोई नगरं सम्प्राप्तवान्। वियतनामस्य विदेशमन्त्रिणा बुई थान सोम इत्यनेन तस्य पारम्परिकरीत्या स्वागतं कृतम्। वियतनामे विदेशमन्त्री ऐतिहासिक ट्रॉन कोक पैगोडा इत्यस्य भ्रमणं कृतवान्। एकस्मिन् सामाजिक अन्तर्जाल सन्देशे असौ कथितवान् यत् भारत वियतनाम देशयोर्मध्ये प्राचीनतमायाः सम्बन्धायाः प्रतीकः ट्रॉन वोक पैगोडा इत्यस्मिन् बोधिवृक्षः अस्ति। तेन कथितं यत् वृक्षोऽयं 49,990 वर्षे राष्ट्रपतिना डॉक्टर राजेन्द्र प्रसाद वर्येण वियतनामस्य राष्ट्रपतये हो ची मिन्ह इत्यस्मै उपहाररूपेण प्रदत्तः। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य मुम्बय्याम् 1,40,000 अन्ताराष्ट्रिय ओलम्पिक समिति सत्रस्य उद्घाटनं कृतवान्। उद्घाटन सत्रावसरे प्रबोधयन् प्रधानमन्त्री निगदितवान् यत् भारतं देशे ओलम्पिक क्रीडानाम् आतिथ्याय
उत्सुकम् अस्ति। प्रधानमन्त्रिणा कथितं यत् अयं स्वप्नः 40,000 भारतीयजनानाम् अस्ति। प्रधानमन्त्रिणा ह्यः जातायां भारत पाकिस्तान दलयोर्मध्ये प्रतिस्पर्धायां विजेत्रे भारतीयदलाय वर्धापनानि प्रदत्तानि। प्रधानमन्त्री सबलं प्रतिपादितवान् यत् क्रीडाः भारतस्य संस्कृतेः जीवनशैल्याः च महत्वपूर्ण भागो वर्तते। असौ प्रावोचत् यत् क्रीडासु न कोऽपि पराजितो भवति, अपितु विजेता भवति उत वा अवगमनम् अधिगच्छति। सहैव क्रीडाः मानवेभ्यः विस्तारणाय उपलब्धिं प्रददाति। प्रधानमन्त्री भारते क्रीडायाः विकासमापनमपि सूचीबद्धं कृतवान्। असौ खेलो इंडिया क्रीडायाः, खेलो इंडिया यूथ क्रीडायाः, खेलो इंडिया शीतक्रीडायाः च वर्णनं कृतवान्। अत्रावसरे प्रवदन् अन्ताराष्ट्रिय ओलम्पिक समित्याः अध्यक्षः थॉमस बाखः समुदीरितवान् यत् भारतं स्वीय गतिशीलतया, दूरदर्शिना युवजनसङ्ख्यया च सह अन्ताराष्ट्रिय ओलम्पिक समितये उपयुक्त प्रणालीं प्रददाति। असौ साम्प्रतं जातायाम् एशिया क्रीडायां सर्वश्रेष्ठ प्रदर्शन कृतेभ्यः भारतीयजनेभ्यः, भारतीयक्रीडकेभ्यः वर्धापनानि प्रदत्तवान्। देशस्य 11 राष्ट्रपतेः डॉक्टर एपीजे अब्दुल कलाम वर्यस्य जयन्त्युपलक्ष्ये अद्य आदेशे विश्व विद्यार्थी दिवसः समाचर्यते। भारतस्य मिसाइल मैन इति नाम्ना प्रख्यातस्य डॉक्टर एपीजे अब्दुल कलाम वर्यस्य जन्म 1930 अक्टूबर मासस्य 15 दिनाङ्के तमिलनाडोः रामेश्वरम् इत्यत्र अभूत्। असौ 2002 वर्षतः 2007 पर्यन्तं भारतस्य 11 राष्ट्रपति पदम् अलङ्कृतवान् आसीत्। रामेश्वरं स्थानस्य अल्पग्रामतः दिल्ल्याः राष्ट्रपति भवनं यावत् डॉक्टर कलाम वर्यस्य जीवनं सर्वान् प्रेरयति। अद्य राष्ट्रपति पदासीना द्रौपदी मुर्मुः राष्ट्रपति भवने एतस्मै प्रसिद्ध वैज्ञानिकाय पूर्व राष्ट्रपतये एपीजे अब्दुल कलाम वर्याय तस्य 92तमायां जयन्त्यां श्रद्धाञ्जलिं समर्पितवती। प्रधानमन्त्रिणा अपि पूर्व राष्ट्रपतये राष्ट्रनिर्माणे तस्य अकथनीय योगदानस्य प्रशंसां कुर्वता श्रद्धाञ्जलिः समर्पिता। अत्रावसरे प्रधानमन्त्री एकस्मिन् सन्देशे लिखितवान् यत् कलामवर्यः स्वीय विनम्र व्यवहारेण अलौकिक वैज्ञानिक प्रतिभात्वेन ज्ञायते। एतेन कारणेन जनानां प्रियो अपि आसीत्। असौ अवदत् यत् कलामवर्येण अनेकानि रुचिकर पुस्तकानि अपि विरचितानि आसीत्। युववंशानां मध्ये अयं वर्यः लोकप्रियो आसीत्। आईसीसी इति विश्वचषक क्रिकेट प्रतिस्पर्धायां इंग्लैंड अफगानिस्तान दलयोर्मध्ये प्रतिस्पर्धा नवदिल्ल्यां अरुण जेटली प्रांगणे प्रचलति। इंग्लैंड दलं टॉस इति प्रक्रियां विजित्य कन्दुक प्रक्षेपणाय निर्णीतवत्। अन्ते च मुख्यवार्ता पुनरेकवारम्। अजय अभियानान्तर्गतं विमानद्वयेन अद्य प्रातः इस्राएल देशतः 170,400 भारतीय नागरिकाः प्रत्यावर्तिताः। इस्राएल सेनया द्वयोः सीमवर्ती ग्रामयोः आक्रमणस्य नेतृत्वकर्तुः एकस्य हमास सेनाध्यक्षस्य वधस्य उल्लेखः कृतः। विदेशमन्त्री एस जयशंकरः वियतनाम सिंगापुरयोः 6 दिवसीय यात्रायां हनोई नगरं सम्प्राप्तवान्। ऋतुविज्ञान विभागेन तमिलनाडु, केरल, जम्मूकश्मीर, लद्दाख, हिमाचल प्रदेशेषु अतिवृष्टेः संभावना प्रख्यापिता। महाराष्ट्रस्य छत्रपति संभाजीनगर जनपदे बसयान दुर्घटनायाम् अद्य प्रातः 12 जनाः दिवंगताः जाताः। राष्ट्रपति द्रौपदी मुर्मुः, प्रधानमन्त्री च नरेन्द्र मोदी दुःखं प्रकटितवन्तौ। अपि च आईसीसी इति पुरुषाणां विश्व क्रिकेट चषक प्रतिस्पर्धायाम् अद्य इंग्लैंड अफगानिस्तान दलयोर्मध्ये प्रतिस्पर्धा प्रचलति। इति वार्ताः।